श्री सीतारामचंद्राभ्यां नमः। श्रीमद्वाल्मीकि रामायणं बालकांडं षोडशः सर्गः। ततो नारायणो विष्णुः नियुक्तः सुरसत्तमैः जानन्नपि सुरानेवं श्लक्ष्णं वचनं ब्रवीत्। उपायः को वधेतस्य राक्षसाधिपतेः सुराः यमहं तं समास्थाय निहन्यामृषिकण्टकम्। एवमुक्ताः सुराः सर्वे प्रत्युचुर्विष्णुमव्ययम् मानुषं रूपमास्थाय रावणं जहि संयुगे। सहितेऽपि तपस्तीव्रं दीर्घकालमरिन्दमः येन तुष्टो भवद्ब्रह्मा लोककृल्लोकपूर्वजः। सन्तुष्टः प्रददौ तस्मै राक्षसाय वरं प्रभुः नानाविधेभ्यो भूतेभ्यो भयं नान्यत्र मानुषात्। अवज्ञाताः पुरा तेन वरदाने हि मानवाः एवं पितामहात् तस्मात् वरदानेन गर्वितः। उत्सादयति लोकान् स्त्रीन् स्त्रियश्चाप्युपकर्षति तस्मात् तस्य वधो दृष्टो मानुषेभ्यः परन्तप। इत्येतद्वचनं श्रुत्वा सुराणां विष्णुरात्मवान् पितरं रोचयामास तदा दशरथं नृपम्। स चाप्यपुत्रो नृपतिः तस्मिन् काले महाद्युतिः अयजत् पुत्र्यामीष्टिं पुत्रेप्सुररिसूदनः। स कृत्वा निश्चयं विष्णुः आमन्त्र्य च पितामहम् अन्तर्धानं गतो देवैः पूज्यमानो महर्षिभिः। ततो वै यजमानस्य पावकादतुलप्रभं प्रादुर्भूतं महद्भूतं महावीर्यं महाबलम्। कृष्णं रक्ताम्बरधरं रक्तास्यं दुन्दुभिस्वनं स्निग्धहर्यक्षतनुजश्मश्रुप्रवरमूर्धजम्। शुभलक्षणसम्पन्नं दिव्याभरणभूषितं शैलशृङ्गसमुत्सेधं दृप्तशार्दूलविक्रमम्। दिवाकरसमाकारं दीप्तानलशिखोपमं तप्तजाम्बूनदमहीं राजतान्तपरिच्छदां दिव्यपायससम्पूर्णां पात्रीं पत्नीमिव प्रियां प्रगृह्य विपुलां दोर्भ्यां स्वयं मायामहीमिव। समवेक्ष्याब्रवीद्वाक्यम् इदं दशरथं नृपम् प्राजापत्यं नरं विद्धि मामिहाभ्यागतं नृप। ततः परं तदा राजा प्रत्युवाच कृताञ्जलिः भगवन् स्वागतं तेस्तु किमहं करवाणि ते। अथो पुनरिदं वाक्यं प्राजापत्यो नरोब्रवीत् राजन्नर्चयता देवान् अद्य प्राप्तमिदं त्वया। इदं तु नृपशार्दूल पायसं देवनिर्मितं प्रजाकरं गृहाण
धन्यमारोग्यवर्धनम् भार्याणामनुरूपाणाम् अश्नीतेति प्रयच्छ वै तासु त्वं लप्स्यसे पुत्रान् यदर्थं यजसे नृप तथेति नृपतिः प्रीतः शिरसा प्रतिगृह्यताम् पात्रीं देवान्न सम्पूर्णां देवदत्तां हिरण्मयीम् अभिवाद्य च तद्भूतम् अद्भुतं प्रियदर्शनम् मुदा परमया योक्तः चकाराभिप्रदक्षिणम् ततो दशरथः प्राप्य पायसं देवनिर्मितं बभूव परमप्रीतः प्राप्य वित्तमिवाधनः ततस्तदद्भुतप्रख्यं भूतं परमभास्वरं संवर्तयित्वा तत्कर्म तत्रैवान्तर्धीयत हर्षरश्मिभिरुद्योतं तस्यान्तःपुरमाबभौ शारदस्याभिरामस्य चन्द्रस्येव नभोंशुभिः सोऽन्तःपुरं प्रविश्यैव कौसल्यामिदमब्रवीत् पायसं प्रतिगृह्णीष्व पुत्रीयं त्विदमात्मनः कौसल्यायै नरपतिः पायसार्धं ददौ तदा अर्धादर्धं ददौ चापि सुमित्रायै नराधिपः कैकेय्यै चावशिष्टार्धं ददौ पुत्रार्थकारणात् प्रददौ चावशिष्टार्धं पायसस्यामृतोपमम् अनुचिन्त्य सुमित्रायै पुनरेव महामतिः एवं तासां ददौ राजा भार्याणां पायसं पृथक् ताश्चैवं पायसं प्राप्य नरेन्द्रस्योत्तमस्त्रियः सम्मानं मेनिरे सर्वाः प्रहर्षोदितचेतसः ततस्तुताः प्राश्यतमुत्तमस्त्रियो महीपतेरुत्तमपायसं पृथक् हुताशनादित्यसमानतेजसो अचिरेणगर्भान् प्रतिपेदिरे तदा ततस्तु राजा प्रतिवीक्ष्यताः स्त्रियः प्ररूढगर्भाः प्रतिलब्धमानस बभूव हृष्टस्त्रिदिवे यथा हरिः सुरेन्द्रसेधर्षिगणाभिपूजितः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये बालकाण्डे 16 सर्गः।